हरि ओम् सर्वेभ्यः नमस्कारः। येनाक्षरसमं नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं तद्रुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतकक्षायाः विषयः किञ्चित् सवर्णसंज्ञाप्रकरणे स्मः। सवर्णसंज्ञा विधीयते तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रेण। तथैव द्रव्यवर्णयोः मिथः सावर्ण्यं वाच्यम् इति वार्तिकेन च। तथा विहितस्य तुल्यास्य प्रयत्नं सवर्णम् इति विहितस्य विहितायाः सवर्णसंज्ञायाः निषेधः क्रियते नाज्झलौ इति सूत्रेण। अच् हलौ स्वराः व्यञ्जनानि च परस्परं सवर्णसंज्ञाः न स्युः। तथैव आकारस्य हल्भिः सह सावर्ण्यं नास्ति इति निषिध्यते नाज्झलौ इति सूत्रेण। एवं सवर्णसंज्ञायां ज्ञातायाम् अणुदित् सवर्णस्य चाप्रत्ययः इति सूत्रेण अविधीयमानः अण् उदित् च सवर्णस्य संज्ञा स्यात् सवर्णस्य ग्राहकत्वं विधीयते। यः अण् अविधीयमानः भवति सः सर्वर्णानामपि ग्रहणं करोति। अर्थात् अ इति युक्ते 18 अकाराणामपि ग्रहणम्, इ इत्युक्ते 18 इकाराणां ग्रहणम् इत्यादिरीत्या ज्ञातं सवर्णग्रहणम्। किन्तु इदानीं कश्चन प्रश्नः उदेति। अविधीयमानः अण् सवर्णान् गृह्णाति इत्युक्ते केषुचित् प्रदेशेषु दोषः जायते। यथा अतो भिस् ऐस् इति एकं सूत्रमस्ति। अतः भिसः ऐस् अकारान्तात् प्रातिपदिकान्तरस्य भिस् प्रत्ययस्य ऐस् इति आदेशः क्रियते। यथा राम इति प्रातिपदिकात् भिस् प्रत्यये परे भिस् प्रत्ययस्य ऐस् आदेशे कृते वृद्धौ रामैः इति रूपं जायते। सर्वत्र रामैः कृष्णैः गजैः इत्यादिरीत्या यत्र अकारान्तं भवति प्रातिपदिकं तत्र भिसः ऐस् आदेशः क्रियते। इदानीं यथा अस्माभिः पूर्वं ज्ञातम् अ इत्युक्ते सर्वेषाम् अकाराणां ग्रहणं भवति। तथैव अत्रापि अकारान्ताद् इत्युक्ते दीर्घ अकारान्तात् प्रातिपदिकादपि ऐसादेशः प्रत्ययस्य ऐसादेशः भवति वा इति प्रश्नः। तथा विश्वपा इति आकारान्तं प्रातिपदिकम् अस्ति, तस्मात् तस्य भिसः ऐसादेशः भवति वा? यदि भवेत् तर्हि विश्वपैः इति किमपि स्यात्, किन्तु रूपं दृश्यते विश्वपाभिः इत्येव। ऐसादेशः न भवति। अकारान्तस्य उक्तेपि अत्र अकारः न विधीयमानः। अनेन सूत्रेण भिस् प्रत्ययस्य ऐस् आदेशः विधीयते। ऐस् विधीयमानः न तु अकारः। तस्मात् अणुदित् सवर्णस्य च प्रत्ययः इति सूत्रेण यदि अत्रापि सवर्णानां ग्रहणं स्यात् तर्हि आकारान्तात् प्रातिपदिकादपि भिस् प्रत्ययस्य ऐस् आदेशः स्यात् इति आपत्तिः। Problem is we define that any and which is not vidhiyamana will collect its savarnas. That is why when we say akasavarne dirgha, we do it both for itya arihi hrasva akara and also for a dirgha akara as in vidya alayah vidyalaya. If we apply this everywhere, there are some problems. For example, there is a sutra called ato bhisa ais, which tells you that if a pratipadika is akaranta and if a pratipadika is akaranta, the bhis pratyaya which is following that pratipadika will get an adesha called ais. So Rama bhihi becomes Rama ais, Ramaihi is the rupa which we get using this sutra. But if we use anudit savarnasya pratyaya here also, then even when the bhis is in front of a dirgha akara, then also you will have to do ais adesha. But it is seen that it is not the case. If it is dirgha akara, you do not get ais adesha. So how do we prevent this? As long as you are saying anudit savarnasya cha pratyaya, the ais adesha will be applicable even for a dirgha akara.
Similarly, you have a sutra called Rutoni Sarvanamasthana. It says the ni and Sarvanamasthana. There are a few pratyayas which are following a Rikaranta Pratipadika. Will get guna. That is what the sutra tells. Rikarantasya Pratipadikasya गुणः विधीयते. दीर्घऋकारान्तस्य अपि भवति वा इति प्रश्नः. ह्रस्वऋकारान्तस्य यः गुणः विहितः सः दीर्घस्यापि भवति वा. यदि अनुदित्सवर्णस्य चाप्रत्ययः इति स्वीक्रियते तर्हि दीर्घऋकारान्तस्यापि स्यात्, किन्तु न भवति. अतोभिस ऐस् इति सूत्रं दीर्घ आकारात् परस्य भिसः न भवति. ऋतोनि सर्वनामस्थानयोः इति विहितः गुणः दीर्घऋकारान्तात् परस्य दीर्घऋकारान्तस्य प्रातिपदिकस्य न भवति. कथं न भवति इति चेत् पुनः एकं सूत्रमस्ति. वर्णग्राहकसूत्रस्य नियोगः. अयं योगः तपरस्तत्कालस्य. पदद्वयमस्ति. तपरः तत्कालस्य इति छेदः. तत्र तपरः इति पदं द्विवारम् आवर्त्यते. तपरः तपरः इति. यतोहि द्वेधा विग्रहः प्रदर्श्यते. तपरः तत्कालस्य. पूर्वसूत्रात् अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रात् अण् इति अनुवर्तते. अण् तपरः तत्कालस्य. यः कोऽपि अण् तपरः भवति चेत् तत्कालस्यैव ग्राहकः भवति इति सूत्रार्थः. कः अर्थः? तपरः इत्युक्ते कः इति चेत् तः परः यस्मात् सः तात् परश्च इति तपरः. तपर इति शब्दस्य द्वेधा विग्रहः क्रियते. प्रथमविग्रहे तः परः यस्मात् सः. यस्मात् वर्णात् तकारः परः. That varna which is followed by a takara is tapara. Okay. In the other vigraha, tat paraha, takarat paraha. That varna which follows a takara. So basically you get both a varna which is preceding a takara and following a takara. Both of these can be called tapara. One of them is a tatpurusha samasa and the other is a bhuvi. You get both a letter which is preceding takara and a letter which is following takara. That is called tapara. So if an is tapara, means if one of those words, if a is either followed by t or is preceded by t, tat kalasya. Tat nama yaha uchcharyate saha. If a is being pronounced, that is called tat. Uchcharyamana samakalasya samnyasya. Yasmin kale saha varnaha uchcharyate tatkalasya grahakah bhavati. अर्थात् इदानीं ह्रस्वाकारः उच्चार्यते. अत् अतोभिस्त ऐस् इत्यत्र किम् अस्ति? अतः इत्यस्ति. अत् तः परः यस्मात् सः. तपरः अकारः. अकारात् परत्वेन तकारः विद्यते. अत् इति. तत्र च ह्रस्वाकारः उच्चार्यते. तस्मात् तपरः यस्मात् अकारात् तकारः परे अस्ति सः अकारः उच्चार्यमान समकालस्यैव यस्मिन् काले उच्चार्यते. अर्थात् अतः ह्रस्वाकारः उच्चार्यते. तस्मात् ह्रस्वस्यैव अकारस्य ह्रस्वाणामेव अकाराणां ग्राहकः भवति इति सूत्रार्थः. अत् इत्युक्ते ह्रस्वाकाराः. ह्रस्वाकारस्य कति प्रभेदाः इति चेत् 6 प्रभेदाः भवन्ति. उदात्त अनुदात्त स्वरिताः, पुनः अनुनासिक अननुनासिक इति ह्रस्वाकारस्य ये 6 प्रभेदाः सन्ति तेषामेव ग्रहणं भवति. परस्तत्कालस्य इति सूत्रेण यस्मात् वर्णात् तकारः परे अस्ति अथवा यः वर्णः तकारात् परतः अस्ति सः वर्णः केवलं समकालवर्णानेव गृह्णाति. अनुदित्सवर्णस्य च प्रत्ययः इति सूत्रेण किम् उक्तं? सर्वेषां सवर्णानां ग्रहणं भवति इति उक्तम्. इदं सूत्रं नियमसूत्रम्. अनुदित्सवर्णस्य च प्रत्ययः इति सूत्रेण सर्वेषां सवर्णानां ग्रहणे प्राप्ते इदं सूत्रं नियामयति. किमिति? तत्कालानामेव ग्रहणं भवति इति. This sutra is called a niyama sutra. Why is this a niyama sutra? If we just say a, Anudit Savarnasya cha pratyaya will tell you that we can collect 18 all savarnas of akara with it. But this sutra tells you if the takara happens to be followed by a takara, then you will collect only the 6
parts. Whatever is of the same kala. Kala is either Hrasva, Dirgha or Pluta. So you will collect only that kala and you will not collect all the savarnas. From all savarnas, you are limiting the grahana to only tat kala. That is why this is a niyama sutra. Okay. Tat kalaha means uchcharyate tasya kala sadrishaha kalaha yesham tesham eva varnanam grahanam bhavati. अतः अतोभिस ऐस् इति अत् इति तपरः इदमेव तपरकरणम् इत्युच्यते तपरकरणात् अ इति ह्रस्व अकारस्यैव ग्रहणं दीर्घ अकारस्य ग्रहणं न भवति एवमेव अत्रापि ऋतो इ सर्वनामस्थानयोः इत्युक्ते ऋत् इति तपरकरणत्वात् ऋ इत्यनेन ह्रस्वऋकारस्यैव ग्रहणं भवति दीर्घऋकारस्य अथवा प्लुतऋकारस्य ग्रहणं न भवति इति तपरस्तत्कालस्य इति सूत्रस्य अर्थः तद्वयं वर्तते तपरः तपरः किमर्थं द्विवारम् एकवारं तः परः यस्मात् सः यस्मात् वर्णात् तकारः परे अस्ति सः परः पुनश्च तपरः इत्युक्ते तात् परः तकारात् परः तपरः तः परः यस्मात् सः तात् परश्च उच्चार्यमान समकालस्यैव संज्ञा स्यात् इति सूत्रार्थः नियमसूत्रम् अणुदित् सवर्णस्य साप्रत्ययः इति सूत्रेण सर्वेषां सवर्णानां ग्रहणे प्राप्ते अनेन सूत्रेण नियम्यते किमिति यदि एव अण् तपरः भवति तर्हि तत्कालानां सवर्णानामेव ग्रहणं करोति न तु सर्वेषां सवर्णानाम् तेन अत् इत् इत्यादयः षण्णां संज्ञाः इदानीं पूर्वत्र किमुक्तं तदेवम् अ इति अष्टादशानां संज्ञा इत्युक्तं केवलम् अ इति उच्यते चेत् अष्टादश प्रभेदानां ग्रहणं भवति अत् इति तकारेण सह उच्चार्यते चेत् षण्णां ग्रहणं ह्रस्व उदात्त अनुनासिका ह्रस्व उदात्त अननुनासिका ह्रस्व अनुदात्त अनुनासिका ह्रस्व अनुदात्त अननुनासिका ह्रस्व स्वरित अनुनासिका ह्रस्व स्वरित अननुनासिका इति ये षट् प्रभेदाः ह्रस्वस्य ये षट् प्रभेदाः तेषामेव ग्रहणं भवति अत् एव अत्रैव अस्ति एतेषां षण्णां भेदानां ग्रहणं भवति एवम् इत् इत्युक्ते षट् इकाराः उत् इत्युक्ते षट् ह्रस्व उकाराः ऋत् इत्युक्ते किम् इति चेत् द्वादशानां न केवलं ऋकारस्य ऋवर्णयोः मिथः सावर्ण्यं वाच्यम् इति उक्तं तस्मात् ह्रस्वऋकारस्य ये षट् प्रभेदाः तथैव ह्रस्व ऋकारस्य षट् प्रभेदाः आहत्य द्वादशानां ग्रहणं भवति ऋतः इत्युक्ते द्वादशानां ग्रहणम् इति तपरस्तत्कालस्य इति सूत्रम् अत्र अपरः इत्यस्य द्वेधा विग्रहः प्रदर्शितः तः परः यस्मात् सः तात् परश्च इति तः परः यस्मात् सः इत्यस्य उदाहरणं प्रदर्शितम् अत् इत् उत् ऋत् सर्वत्र तः यस्मात् परः सः इति तात् परः इत्यस्य किम् उदाहरणम् इति चेत् वृद्धिरादैच् इति अग्रिमं सूत्रम् अष्टाध्याय्याः प्रथमं सूत्रं वृद्धिरादैच् अष्टाध्यायी आरभ्यते एव वृद्धिरादैच् इति सूत्रेण पदद्वयमस्ति वृद्धिः आदैच् इति किमुच्यते अनेन सूत्रेण वृद्धि इति संज्ञा विधीयते इदमपि संज्ञासूत्रं वृद्धिसंज्ञा अनेन सूत्रेण विधीयते तस्य भवति वृद्धिसंज्ञा इति चेत् आद् ऐच् च वृद्धिसंज्ञः स्यात् इति उच्यते आ इत्युक्ते आकारः ऐच् इत्युक्ते प्रत्याहारः ए ओङ् ऐ औच् ऐ औ इति द्वयोः वर्णयोः प्रत्याहारः ऐच् इति आ ऐ औ इत्येतेषां वर्णानां वृद्धिः इति संज्ञा भवति इति सूत्रार्थः मध्ये दृश्यते कश्चन तकारः आ त् ऐच् किमर्थं तकारः इति चेत् तात् परः तपरः तकारात् परः यः अस्ति ऐच् वर्णः सः तत्कालस्यैव संज्ञा स्यात् इत्युक्ते ऐ इत्युक्ते केषां वर्णानां ग्रहणं भवति एतः द्वादशानां ए ओ ऐ औ इत्येते वर्णाः प्रत्येकं द्वादशप्रभेदानां ग्राहकाः ए ऐ इत्युक्ते दीर्घ ऐकारस्य षट् प्रभेदाः प्लुत ऐकारस्य षट् प्रभेदाः दृश्यन्ते किन्तु अयं यः अत्र अस्ति ऐकारः सः तपरः
तपरत्वात् तत्कालस्यैव संज्ञा भवति। तत्कालः नाम अत्र दीर्घः, ऐकारस्य ह्रस्वः नास्ति, अत्र उच्चार्यमाणः दीर्घः, तस्मात् दीर्घ ऐकारस्यैव ग्रहणं भवति। एवमेव औ इत्युक्ते दीर्घ औकारस्यैव ग्रहणं भवति। कः अर्थः? दीर्घ आकारस्य, दीर्घ ऐकारस्य, दीर्घ औकारस्य च वृद्धिः इति संज्ञा व्याकरणशास्त्रे। वृद्धिः इति संज्ञा भवति दीर्घाणामेव। दीर्घ आकार ऐकार औकाराणां कृत ऐकार औकारयोः ग्रहणं नास्ति। तस्मात् अत्र तपरत्वम् उपयुक्तम्। आत् इति तपरः, तात् परः तपरः, ऐच् इति तपरः भवति। ऐकारः औकारश्च सम उच्चार्यमाण समकालस्य अर्थात् दीर्घस्यैव ग्राहकं भवति इति सूत्रार्थः। वृद्धिः अस्य सूत्रस्य विषये किमपि अस्ति। प्रथमं सूत्रम् इति उक्तम्। अष्टाध्याय्याः आदिमं सूत्रं भवति वृद्धिरादेः। सामान्यतः यदा अस्माकं शास्त्रग्रन्थान् पठामः तत्र सर्वत्र मङ्गलं विना आरम्भः न क्रियते। सर्वत्र श्लोके शास्त्रे वा काव्ये वा सर्वत्र मङ्गलादीनि मङ्गलमध्यानि मङ्गलान्तानि च शास्त्राणि प्रथन्ते इति महाभाष्ये अस्ति। शास्त्रं नाम आदावपि मङ्गलं भवेत्, मध्येपि भवेत्, अन्तेपि भवेत् इत्यादिरीत्या महाभाष्यकारैः उक्तमस्ति। किन्तु पाणिनिना मङ्गलश्लोकरीत्या किमपि न रचितं। किन्तु वृद्धिः इति यदुक्तं, पाणिनिः सूत्रकारः, सूत्रस्य प्रथमं लक्षणं भवति अल्पाक्षरम्, अतः सः मङ्गलमपि अल्पाक्षरैरेव करोति। वृद्धिः इत्येव तस्य मङ्गलसूचकं पदम्। वृद्धिः इति पदेन एव सः मङ्गलं कृत्वा ग्रन्थस्यापि उपयुक्तरीत्या वृद्धिशब्दम् उपयुक्तवान् अस्ति। वृद्धिः इति संज्ञा आदैच् इति संज्ञिनः, आकार ऐकार औकाराः संज्ञिनः, वृद्धिः इति संज्ञा। यदा यदा संज्ञासूत्रं पठामः तत्र प्रश्नः उदेति, संज्ञासूत्रस्य प्रयोजनं कुत्र? यतोहि केवलस्य संज्ञायाः किमपि प्रयोजनं नास्ति। There is no use of a samya, a name by itself, unless that name is used elsewhere. That name has no meaning. Without a purpose, he wouldn't have created a name. So, whenever we study a samya sutra, along with it, we should also know where is this samya sutra used. So, a few examples include, one is the Vruddhirechi. Vruddhirechi is the general sutra for Vruddhi Sandhi. Tava eva, tavaiva. Akaradechi pare vruddhihi bhavati. Where he does not say ekara, aikara is the adesha or aukara is the adesha. He says vruddhi. So if it is vruddhi, you have to decide which is the vruddhi letter which you will use. Similarly, mrijer vruddhi. Mrijadhatoho vruddhihi bhavati. Marshti iti rupam sahaya. Eshu sthaleshu vruddhi iti samnyayaha prayojanam asti. So vruddhiradeich. The taparakarana is here for I, to make sure that you will get vruddhi samya only for dirgha ikara and dirgha ukara and not for plutas. Vruddhiradech. Dvimam sutram, ashtadhyayah dviyam sutram, adem gunaha. Paradvayamasti atrapi, adem gunaha. Guna iti samya vidhiyate. व्याकरणशास्त्रे गुणः इत्युक्ते अकार एकार औकाराः एतेषां गुणः संज्ञा विद्यते। अदेङ् गुणः अ इत्युक्ते अकारः, एङ् इत्युक्ते एकारः ओकारश्च। अ ए ओ इत्येतेषां वर्णानां गुणः इति संज्ञा विधीयते। अत्रापि पाणिनिः अपरकरणं करोति। अत्रापि तकारः अस्ति अ एङ्। अत्र तकारस्य उभयथा प्रयोजनम् अस्ति। अत् इत्यपि तपरकरणं, तु एङ् इत्यपि तपरकरणम्। अत् इत्यत्र कथं तः परः यस्मात् सः तपरः अयम् अकारः, तः परः यस्मात् सः अकारः तपरः, ताः परः एङ् इत्यपि तपरः। तस्मात् उच्चार्यमाण समकालस्य अयम् अकारः ह्रस्वतया उच्चार्यते। ह्रस्व एकमात्राकारे उच्चार्यते, तस्मात् अकारेण ह्रस्व अकारस्यैव ग्रहणं भवति। एङ् इत्यत्र ए ओ इति उभावपि दीर्घौ उच्चार्यते, तस्मात् ताभ्यां दीर्घयोरेव ग्रहणम्। आहत्य कः अर्थः?
ह्रस्वस्य आकारस्य दीर्घयोः एकार ओकारयोः व्याकरणशास्त्रे गुणः इति संज्ञा भवति इति सूत्रार्थः। अस्मिन् सूत्रेपि तपरकरणम् अस्ति। Panini has used taparakarana here also, and here the t serves both purposes. It qualifies the preceding letter and also the succeeding letter. The preceding letter is a, which is a hrasva. So at means hrasva akarasya. Similarly, eng is preceded by t. So eng is also tapara. So this eng is being pronounced as dirgha. So eng, t eng means dirgha ekara okarayoh. So putting it together, guna is a samya which is given for hrasva akara, dirgha ekara and dirgha okara. The dirgha and pluta forms of akara do not get guna samya. The pluta forms of a and o also do not get guna samya. What this sutra tells. So guna iti samya बहुधा उपयुज्यते व्याकरणशास्त्रे। उदाहरणार्थम् आद्गुणः इति गुणसन्ध्यौ उपयुज्यते। रमा ईशः इत्यस्ति चेत् रमेशः केन सूत्रेण आद्गुणः इति सन्धिविधायकं सूत्रं। गुणसंज्ञाविधायकं सूत्रं भवति अदेङ्गुणः, गुणसन्धिः आद्गुणः इति सूत्रेण अग्रे क्रियते। एवमेव मिदेर्गुणः इत्यस्ति, मिदधातोः गुणः भवति। हृदि गुणः इति संज्ञाद्वयम् अनेन सह तपरकरणमपि ज्ञातव्यम्। अग्रे अन्याः संज्ञाः उच्यन्ते। भूवादयो धातवः। धातुः नाम कः इति प्रश्नः। भूवादयः धातवः। भू वा इत्यादयः धातुसंज्ञाः स्युः। भू इति कश्चन धातुः, वा इत्यपि कश्चन धातुः। एतादृशाः शब्दस्वरूपाः धातुसंज्ञाः भवन्ति इति सूत्रार्थः। कः अर्थः? भू आदिः येषां ते। भू इति आरभ्य सर्वैः ज्ञातव्यम्। अष्टाध्याय्याम् there are few appendices for Ashtadhyayi. You have the main Ashtadhyayi itself. Along with that, you have other appendices. One of these is the Dhatu Patha, in which Panini lists all the dhatus. There is a Ganapatha in which he declares classes of words. There is Linganashasana in which he tells about lingas of different words. Sutrapatha, Dhatupatha, Dhanapatha, Ganapatha, Linganashasana and Shiksha. There is Paniniya Shiksha in which he talks about the pronunciation of letters. So these five together are called as Kantakam Paniniyakam. The five. Or you have the Dhatu Patha. Dhatu Patha is a list of the dhatus along with meaning. Some the meanings were actually not by Panini. It is what this will be. The meanings were added by somebody later. But still you have the Dhatu Patha in which he lists around 2000 dhatus. Dhatus are verbs. These dhatus are the base, the root for almost all types of words which we find in Sanskrit. Barring a very few words which are the unadis, all words of Sanskrit are said to be derived from dhatu. So what is a dhatu? Yes, bhu vadaya, bhu ityadaya. The list of words starting from bhu are called dhatus. Another example is va. The सूत्रार्थः is क्रियावाचिनः भ्वादयः धातुसंज्ञाः स्युः। भ्वादयः शब्दस्वरूपाः भूसत्तायाम् एधवृद्धौ इत्यादिरीत्या धातुपाठः यः विहितः तस्मिन् धातुपाठे ये शब्दाः निर्दिष्टाः ते धातुः इति संज्ञां प्राप्नुवन्ति। कदा क्रियावचनत्वे सति, यदा ते क्रियावाचकाः तदैव धातुसंज्ञा भवति। There are two conditions for a particle to be called a dhatu. The first condition is it should be listed in the dhatu patha. That is, it should be one among the nearly 2000 forms which have been listed by Panini as dhatu. Not only that, it should also be a word which indicates an action. When both these conditions are satisfied, that particular shabda will be called as dhatu. So why both conditions? Yeah. There is a dhatu called va.
वा वागतिगन्धनयोः इति धातुः वाति वातः वान्ति वायुः वाति इत्यादिरीत्या प्रयोगः अस्ति। अस्मिन् वाति इति रूपे अयं क्रियावाची अयं शब्दस्वरूपः। किन्तु करोषि न वा वा इति विकल्पार्थकः अपि वा शब्दः अस्ति। इदानीं धातुसंज्ञा वा इति धातुपाठे पठितमस्ति, किन्तु सर्वेषु अर्थेषु तस्य धातुसंज्ञा नास्ति। यदा क्रियावचनः भवति, क्रियां वदति, तदैव तस्य धातुसंज्ञा। यदि स एव शब्दः अन्यस्मिन् अर्थे क्रियाभिन्नार्थे प्रयुज्यते तदा तस्य धातुसंज्ञा नास्ति। Va is a word which is in the dhatu patha. In the dhatu patha, it denotes the kriya. Va means to blow or to move or to the wind flows or the wind blows. That is why we use vati. Okay? In such a case, it is an action word. For the same athava, na, va. In such cases, you are using it in the sense of or. Okay? So va is a dhatu only when it is a kriya vachana. So even for words which are in the dhatu patha, they will be called dhatus only when they are indicating an action. So words which are not in the dhatu patha, even if they indicate action, will not be dhatus. For example, there is something called hiruk, is an avyaya which is in varjanarthaka. Varjana means to leave. Varjayitva, tyaktva ityartha. Ayam shabdaha yadyapi kriyavachanah kriyam vadati tathapi dhatu pathe hiruk ityasya parigananam nasti. Tasmad ayam na dhatuh. A dhatu has to satisfy both conditions. It has to be in the dhatu patha, it has to be indicating an action. If either of these is not satisfied, it will not be a dhatu. Bhuvadayah dhatavah. Kriyavachinah bhadayah dhatu samyah. धातु इति संज्ञा तु बहुत्र उपयुज्यते। सर्वे किं प्रत्ययाः सर्वे कृत् प्रत्ययाः धातु संज्ञाम् आश्रित्यैव प्रवर्तन्ते। धातोः इति अधिकारः, तस्मिन् अधिकारे प्रत्ययाः विधीयन्ते। अन्यानि अपि कार्याणि सन्ति। अतो धातोः, धातोः कर्मणः समानकर्तृका दीक्षायां वा धातोः एकाचो हलाधे क्रियासमभिहारेण धातोः इत्येव सूत्रमस्ति। धातु संज्ञा। ततः निपाताः, निपात इति संज्ञा अस्ति। पराग्रीश्वरान् निपाताः इति अधिकारसूत्रम्। अनेन सूत्रेण निपाताः इति अधिकारः आरभ्यते। एतत् सूत्रम् आरभ्य अग्रे बहुषु सूत्रेषु प्रत्येकं सूत्रे निपाताः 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 इति अनुवर्तते। कियत् पर्यन्तम् अनुवर्तते इति प्रश्ने प्राक् रीश्वरात् यावत् पर्यन्तं रीश्वर इति शब्दः नागच्छति तावत् पर्यन्तं निपाताः इत्यधिकारः गच्छति इति सूत्रार्थः। वस्तुतः निपाताः इत्येव अधिकारः। This is an adhikara sutra, which is also a samya sutra. It is giving the samya nipata, but the nipata samya is not for one thing. It is for many different things which Panini lists in the next coming sutra. So it is in each of the following sutra, you have to add on nipataha. So it is an adhikara sutra which goes on for some extent. Now, wherever there is an adhikara, there are of deciding how do we know where the adhikara is a question. So the general thing is commentaries. Vyakhyānāti jñāyate etavat paryantam adhikarah iti. Kadachit tu Paninireva sutra eva vadati. In this sutra itself, Panini himself mentions Pragrishvarat. Till you meet some word called Rishvara, you have this adhikara called Nipataha. Now this Rishvara is referenced to a sutra called Adhirishvara. This sutra, Adhirishvara Nipataha, is 1456. The 56th sutra of the 4th pada of the first adhyaya of Ashtadhyaya. Adhirishvara is the 97th sutra in the same pada. So for nearly 40 sutras or 41 sutras, you have this adhikara called Nipata. Till this Rishvara, till you meet this Rishvara Shabda, the Nipata adhikara goes on.
सो पदत्रयं प्राक्निष्पदार्थनिपाताः इति इत्यधिकृत्य अधिकारसूत्रम् अधिकारसूत्राणां विशेषः स्वार्थः इत्युक्ते स्वस्य कोऽपि अर्थः न भवति अस्य सूत्रस्य कोऽपि अर्थः नास्ति अग्रिमसूत्रेषु सर्वत्र निपाताः इत्यस्य योजनं क्रियते तावदेव निपाताः इति संज्ञा अधिक्रियते अधिरीश्वरे इत्येतत् पर्यन्तम् अस्मिन् अधिकारे कानि सूत्राणि सन्ति इति उदाहरणद्वयमेव प्रदर्श्यते कौमुद्याम् अस्मिन् स्थले चादयो सत्त्वे तद्वयं चादयः असत्त्वे इति छेदः चादयः च आदिः येषां ते चादयः चादयः is a gana. And this is where in the Kaumudi are first being introduced to ganas. A gana is a class of words, class of similar words. Putting all of which together, Panini gives some karya. He does this lots of cases. Wherever there is one karya which is applying to a series of words, he puts all those words into one class, which is called a gana. Every gana is named after the first particle of the gana. He does not go to the effort of keeping a separate name. Every gana is called something adi. What adi? The first particle. Since this gana starts with cha, this is called chadi gana. So he says chadi gana, chadayah nama chadi gane pathitaah shabdaah निपाताः इति अधिक्रियते निपातसंज्ञाः स्युः ये शब्दाः चादिगणे पठिताः तेषां सर्वेषां निपाताः निपातः इति संज्ञा भवति कदा भवति यदा असत्त्वे सत्त्वं नाम द्रव्यम् अद्रव्यार्थः द्रव्यार्थः यत्र नास्ति तत्र चादीनां निपाताः इति संज्ञा भवति इति सूत्रार्थः प्रथमं ज्ञातव्यं चादयः नाम के Which are the chadis? Which are shabdas which belong to this class? So he gives all those class, the whatever words belong to each class, he lists separately as the Ganapatha. So if you look at the Ganapatha, you will find that these so many words are there in the Chadgana. Chava, aha, eva, evam. So it goes on. There are a lot of words. You can look at this Gana later. You will find that many famous avyas all belong to this Gana, Chadi Gana. Like Cha itself is a famous avya. Many avyas which we are familiar with are there in this Gana, along with many unfamiliar ones. So all these words will be called nipatas when he says adravyartha. So what is the significance of dravya? What is dravya? Sattvam and dravyam iti parnyayate. Sattvam nama dravyam. Kim nama dravyam? Linga sankhyanvitam dravyam. Yasya lingam bhavati sankhya bhavati tat dravyam. To put it very plainly, a dravya is almost any matter. It's called a dravya. Tarka Shastra gives a different definition for dravya. It says Prithivyatedo Vayumakasha Kanadigam Homanamsi Navaiva. So there are 9 dravyas according to that Shastra. But in general, a dravya is any matter. Okay? Matter is dravya. Whereas quality, action are 2 different things. There are 3 basic parameters. One is dravya, guna and kriya. Dravya is matter. Guna is any quality applying to that matter, and kriya is any action in that matter. The general case is that the guna and kriya always exist only in a dravya. Without a dravya, you cannot show either a guna or a kriya. So both guna and kriya exist within a dravya, but a dravya, matter, is obviously different from guna and kriya. Says adravyartha. When these are not referring to some particular matter, in such cases you get nipata samya for these. What do you mean by that? I think udaharanaihi spashtam bhavishyati. Tata shukam iti ekam padam asti asmin gane. Chadi gane shukam iti patyate. Shukam ityukte shighram ityarthe शीघ्रं गच्छति इत्यर्थे शुकं गच्छति इत्यपि प्रयोगः अस्ति. शीघ्रं नाम न द्रव्यं. शीघ्र, the fast or speed is not matter. It is a
duality. So this is adravyartha. When it is adravyartha, nipata samya bhavati. Nipata samyayaः किं फलं? निपाताः सर्वे अव्ययानि भवन्ति इति अग्रे दृश्यते. इदानीम् इदं निपातम्. तदेव शुकं पश्य. शुकः नाम पक्षिविशेषः. Shuka is also called a parrot. When you are using the word shuka to mean a parrot, it is dravyartha because it is referring to a dravya, a matter. So in this case, you will not get nipata samya. Nipata samya kada bhavati adravyarthaः. सादिगणे पठिताः शब्दाः यदा अद्रव्यार्थाः भवन्ति, द्रव्यवाचकाः न भवन्ति, तदैव तेषां निपातसंज्ञा. यदि द्रव्यवाचकाः तर्हि निपातसंज्ञा नास्ति. अत्र नास्ति. एवमेव पशु इति एकं पदमस्ति निगणे. पशु इत्यस्य सम्यक् इत्यपि अर्थः अस्ति. प्राणिविशेषः पशुः नाम धेनुर्वा वृषभो वा इत्यादयः पशवः सन्ति. पशुं नयन्ति पशुं नयन्ति इत्यर्थे निपातसंज्ञा न भवति. कुतो न भवति? अयम् इदानीं द्रव्यार्थः. अत्र पशुः नाम कश्चन प्राणी नाम द्रव्यं, तस्मात् अत्र निपातसंज्ञा नास्ति. यत्र पुष्टं पशु मन्यते इति क्वचित् प्रयोगः अस्ति. यत् पुष्टं भवति तत् सम्यक् इति मन्यते इत्यर्थे, सम्यक् इत्यर्थे निपातसंज्ञा भवति. किमर्थं? तत्र द्रव्यार्थः नास्ति. यत्र द्रव्यार्थत्वं नास्ति तत्रैव निपातसंज्ञा. असत्त्वे, असत्त्वे नाम अद्रव्यार्थाः आदयः निपातसंज्ञाः स्युः. Can you hear me? Yes, Soumyaji. Okay. No breaks. Maybe a few breaks, but not more than 5 seconds. Okay. साधयो सत्त्वे इत्यनेन निपातसंज्ञा विधीयते. प्रात्वीश्वरान् निपाताः इत्यनेन निपाताः इति अधिक्रियते. साधयो सत्त्वे निपाताः. साधयः असत्त्वे द्रव्यार्थे साधयः निपातसंज्ञाः स्युः इति सूत्रार्थः. प्रादयः इति अग्रिमं सूत्रं. प्रादयः एकमेव पदमस्ति. प्र आदयः प्रादयः. असत्त्वे साधयो सत्त्वे इत्यतः असत्त्वे इति अनुवर्तते. निपाताः प्राग्वीश्वरान् निपाताः इत्यनेन निपाताः इति अधिक्रियते. तस्मात् अद्रव्यार्थाः साधयः तथा इति दीक्षितैः उक्तं. तथा नाम निपातसंज्ञाः स्युः. पूर्वसूत्रेण अद्रव्यार्थाः चादयः निपातसंज्ञाः स्युः इति उक्तम्. अनेन सूत्रेण अद्रव्यार्थाः प्रादयः निपातसंज्ञाः स्युः. प्रादयः प्रादिः इति पुनः कश्चन गणः. यथा चादिः इति गणः आसीत् तथैव प्रादिः इत्यपि गणः. ये अस्माभिः सामान्यतः उपसर्गाः इति ज्ञायन्ते ते एव शब्दरूपाः प्रादयः. अग्रे लिख्यते दीक्षितैरेव. प्र पर अप सम् अनु अव निस् निर् दुस् दुर् दि आङ् नि अधि अपि अति सु सुत् अभि प्रति परि उप इति 22 पदानि सन्ति. एते प्रादयः. प्रादयः अपि अद्रव्यार्थाः यदा असत्त्ववाचिनः तदा निपाताः इति संज्ञा प्राप्नुवन्ति इति सूत्रार्थः. निपाताः इति अधिक्रियते. चादीनाम् अद्रव्यार्थानां चादीनामपि निपातसंज्ञा अस्ति. अद्रव्यार्थानां प्रादीनामपि निपातसंज्ञा अस्ति. अद्रव्यार्थाः प्रादयस्तथा. उपसर्गाः क्रियायोगे गतिश्च उभयत्र प्रादयः इति अनुवर्तते. प्रादयः क्रियायोगे उपसर्गाः. यदा क्रियया सह नाम धातुना क्रियावचनानि धातुसंज्ञानि भवन्ति इति इदानीमेव अधीतम्. क्रियावाचिनः भागः धातुसंज्ञाः स्युः. तादृशैः धातुभिः क्रियावचनैः सह यदा सम्बन्धः अस्ति तदा एतेषां प्रादीनाम् उपसर्गः इति संज्ञा दीयते. Pradi themselves are called upasargas when they are associated with a kriyavachana, with an action word.
Whenever that is why you have gachati, agachati. A is an upasarga because it is associated with a kriya. Whenever the pradis are associated with a kriya, then it is called an upasarga. Pradaya, gatischa. They are also called gati. When the pradis themselves individually, adravyaarthaah pradayah nipaatasamyaah syuh. Pradinam nipataah iti samya asti. यदा क्रियया सह सम्बन्धः अस्ति तदा प्रादीनां संज्ञाद्वयं विधीयते उपसर्ग इति काचन संज्ञा गतिः इति काचन संज्ञा उभे अपि संज्ञे भवतः प्रादीनां when these pradis are associated with kriya vachanas with action words they get two samyas. One is the upasarga samya and the other is the gati samya. So Dikshitar gives the sutrartha together. प्रादयः क्रियायोगे उपसर्गसंज्ञाः गतिसंज्ञाश्च स्युः इति सूत्रार्थः. उपसर्गसंज्ञा is used in many sutras like उपसर्गाद् असमासेपि नोपदेशस्य. It gives an akva. The na becomes na when there is a rekha in the upasarga. That's what it means. उपसर्गस्य अयतौ इत्यादिरीत्या बहुषु स्थलेषु उपसर्गसंज्ञायाः उपयोगः अस्ति. एवमेव गतिसंज्ञा गतिसंज्ञायाः उपयोगः गतिकारकोपपदात् कृत् इति वेदेशक्रियायां किञ्चन सूत्रमस्ति. गतिरनन्तरः इत्यस्ति. कुगतिप्रादयः इति गतिसमासः अस्ति. एवं बहुत्र गतिसंज्ञायाः अपि उपयोगः अस्ति. एते प्रादयः 22 प्रादयः एतेषां तिस्रः संज्ञाः भवन्ति. निपात इति संज्ञा उपसर्ग इति संज्ञा गतिः इति संज्ञा च. अग्रे विभाषा विभाषा इति काचन संज्ञा. न वेति विभाषा सूत्रं. न वा इति विभाषा. निषेधविकल्पयोः विभाषा संज्ञा स्यात्. विभाषा नाम सामान्यतः विकल्पः इत्यर्थः. निषेधस्य न इत्यस्य वा इत्यस्य च यः अर्थः स एव अर्थः विभाषा इति संज्ञायाः. बहुत्र सूत्रेषु पाणिनिः अस्याः संज्ञायाः उपयोगं करोति. विभाषा विभाषा श्वेः नाम श्विधातोः सम्प्रसारणं विकल्पतया भवति. विभाषा जसि जसि सर्वनामसंज्ञा विकल्पेन भवति. अस्य सूत्रस्य विषये महान् विचारः अस्ति महाभाष्ये. किन्तु सामान्यतः विभाषा नाम विकल्पः इत्यर्थः. अस्मिन् अर्थे अन्यान्यपि पदानि उपयुज्यन्ते अस्मिन् शास्त्रे. वा इत्यस्ति, विभाषा इत्यस्ति, अन्यतरस्याम् इत्यस्ति, बहुलम् इत्यस्ति. एतानि चत्वारि पदानि विकल्पार्थकानि शास्त्रे प्रयुज्यन्ते. In this shastra, to mention that a sutra is optional, either you can apply it or not. There are a few words which are used by Panini. He calls them generally as vibhasha here, but it need not be vibhasha in all cases. It can be va, it can be vibhasha, it can be anyatarasyam, and it can be bahulam. So these are four words which are generally used in the sense of optional thing. Okay. So naveti vibhasha. The next sutra. समरूप शब्दस्य अशब्द संज्ञा. Okay. I am not only till here, but if there are no doubts, I will move on to the next system. Are there any questions regarding what we did today? Okay, प्रश्नः अस्ति चेत् पृच्छन्तु. नो चेत् किञ्चित् अग्रे सूत्रद्वयं पठितुं शक्यते. एकं Let's continue.
संरूपं शब्दस्य अशब्दसंज्ञा इति सूत्रम्। चत्वारि पदानि सन्ति। स्वं रूपं शब्दस्य अशब्दसंज्ञा इति सूत्रम्। सामान्यतः लोके कथमस्ति इत्युक्ते इदानीं गाम् आनय इत्युच्यते। गाम् आनय इत्युक्ते किम् आनीयते? कश्चन प्राणिविशेषः, गौः इति यः प्राणी सः आनीयते। इदानीं गो इति शब्दः यः प्राणी अस्ति सः अर्थः। लोके अर्थस्यैव सर्वत्र प्राधान्यं। गां पश्य इत्युक्ते गोरूपपदार्थं पश्य इति अर्थः, न तु गो इति पदं पश्य इति। Always in loka, in vyavahara, means it is the artha is pradhana. Whenever I am saying gam pashya, I mean to say look at the padartha, the go padartha. Go is the pada and the cow, the actual cow is the padartha. So when I say gam pashya, I mean to say look at the padartha cow and not at the pada go. Okay. So similarly, if you have say Agnihi Dahati, it means it is the padartha, the fire, the actual artha, the meaning of that word which burns. It is not the word Agni which burns by itself. It is the padartha which burns. So, in all cases in Loka, by any pada, we generally take the artha. Whether I am saying Vanhi or Agni or Anala or Vaishvanara, I mean the same padartha, which is fire. Okay. But when you come to Vyakarana, you find that it is a very different thing. In Vyakarana, it is Shabda which is pradhana and not the Vyakarana Shastre, Agni bhinna, nama Agni iti padam bhinnam, Vanhi iti padam bhinnam, Anala iti padam bhinnam. Padasyaiva pradhanyam, idam Shabdashastram ityuchyate Vyakaranam. तस्मात् अस्मिन् शास्त्रे शब्दस्यैव प्राधान्यम् अस्ति। अग्निः इत्युक्ते अग्नि इति शब्दः, वायुः इत्युक्ते वायुः इति पदम् एव अस्माभिः स्वीक्रियते, न तु साक्षात् अग्निपदार्थः न वा वायुपदार्थः। तदेव उच्यते अनेन सूत्रेण शब्दस्य स्वं रूपं संज्ञे। शब्दशास्त्रे व्याकरणशास्त्रे शब्दस्य यत् स्वरूपं भवति तस्यैव कार्यं भवति, तदेव संज्ञे। नाम अग्नेर्ढक् इत्यस्ति। अग्निः अग्नेः ढक् इति प्रत्ययः क्रियते। अग्नेः परतः ढक् इति प्रत्ययः भवति। इत्युक्ते किम्? अग्नि इति शब्दात् ढक् इति प्रत्ययः क्रियते। तत् साक्षात् अग्नौ ढक् इति प्रत्ययः स्थाप्यते। You cannot put a pratyaya into the fire. It is the Agni shabda which you are using to do a pratyaya. So Agner Dhaka means the pratyaya is for the shabda called Agni. It will not apply to Vanhi. It will not apply to Anala. It will not apply to Vithi. As far as shabdas are concerned, the meaning does not matter. Kasyapi paryaya padasya Agni shabdasya yaha pratyaya vidhiyate saha Agni iti ya anupurvi akara dakara nakara ikara rupa anupurvi tasyaha anupurvyaha eva bhavati न तु अग्निपदार्थस्य। तस्मादेव वह्नि शब्दस्यापि सः प्रत्ययः न भवति, अनल शब्दस्यापि न भवति, तस्यापि न भवति, केवलम् अग्नि इति शब्दस्य भवति। तदेव स्वं रूपं शब्दस्य, शब्दस्य स्वं रूपं संज्ञे। संज्ञे नाम यस्य संज्ञा विधीयते अथवा यस्य कार्यं क्रियते तस्य संज्ञे। शब्दस्य स्वरूपमेव संज्ञे भवति, अर्थस्य प्राधान्यं नास्ति इति प्रथमः भागः सूत्रस्य। अशब्दसंज्ञा इत्युच्यते। शब्दसंज्ञा नाम का? शब्दशास्त्रे नाम व्याकरणशास्त्रे याः संज्ञाः विहिताः ताः शब्दसंज्ञाः इति विधीयन्ते। तासां विषये का गतिः? इदानीं पूर्वमेव उक्तं वृद्धिरेचि इति अस्ति। आदेचि परे वर्णात् एचि परे तव एव इत्यस्ति। अकारात् एकारे परे वृद्धिः भवति इत्युक्ते किं? वृद्धिः इति पदं भवति वा? वृद्धिः इति सूत्रस्य यतः वृद्धिः इति शब्दस्य यः अर्थः सः भवति वा? There are two opposite cases you should see. The general case is where you have Agni, which is the pada, and fire, which is the padartha.
Similarly, you have vriddhi, which is a pada, and padartha. In Vyakarana, the padartha of vriddhi is a, I, and au. Okay. So there are two cases. When you are saying something for Agni, you do it for the Shabda Agni. You do not take into consideration the meaning of fire. But when you are using vriddhi, the samya vriddhi, you do not put the Shabda vriddhi. If you have tava eva, you do not say tava vriddhi va. You take the meaning of vriddhi, which is a, I, au. You select one of it. You select I and say tavaiva. So there are two opposing cases. So he says swam rupam shabdasya. In all cases, generally in Vyakarana, it is the swarupa of the shabda which gets any karya, except ashabda samya. Shabda samyayaha vishaye na. या शब्दशास्त्रीय संज्ञा भवति वृद्धिः गुणः इति तत्र अर्थस्यैव प्राधान्यम् शब्दशास्त्रीय संज्ञानां विषये अर्थस्य प्राधान्यम् अन्यत्र सर्वत्र शब्दस्य प्राधान्यम् स्वं रूपं शब्दस्य अशब्द संज्ञा शब्दस्य स्वं रूपं संज्ञि शब्दशास्त्रे या संज्ञा तां विना except in cases where it is a व्याकरण शास्त्रीय संज्ञा. If it is a शास्त्रीय संज्ञा, it is the artha which is important. If it is any other shabda, it is the shabda which is important. That is what this sutra says. Swam rupam shabdasya ashabda samya. Okay. I think this is enough for today. Any questions you can ask? Otherwise, excuse. No questions? Okay. I think we'll finish the Samya Prakarana next class. And start the Paribhasha Prakarana. There are only 1, 2, 3, 4, 5, 6, 7, 8 more sutras in the Samya Prakarana. The 4 of them are very, very short sutras. So basically we have 1 or 2 more sutras which require a bit of explanation. After that, we'll be moving on to the Paribhasha Prakarana. So the next class is on Monday. Monday night, 8 o'clock. If you have any doubts, please mail me. Or you can ask now. Should we close this then? येनाक्षर समान्यायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते.